ॐ नमः भगवते वासुदेवाय। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथो गीतार पंचमोऽध्यायः कर्म संन्यास योगः। श्लोक 27। श्री भगवानुवाच स्पर्शान् कृत्वा बहिर्बाह्यन् स्पर्शान् कृत्वा बहिर्बाह्यन् स्पर्शान् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवः चक्षुश्चैवान्तरे भ्रुवः चक्षुश्चैवान्तरे भ्रुवः स्पर्शान् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवः स्पर्शान् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवः प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ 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 प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ स्पर्शान् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे भ्रुवः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ